आद्यादि श्रीमहालक्ष्मीर्देवता श्रीं बीजम् ह्रीं शक्तिः ऐं कीलकम् श्रीमहालक्ष्मी प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। हस्तद्वयेन कमले धारयन्तीं स्वलीलया हारनूपुरसंयुक्ताम् लक्ष्मीं देवीं विचिन्तये। पीतवस्त्रां सुवर्णाङ्गीं पद्महस्ताङ्गजान्विताम् लक्ष्मीं ध्यात्वेति मन्त्रेण स भवेत् पृथिवीपतिः। मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रतीं नागं लिङ्गं च योनिं च बिभ्रतीं चैव मूर्धनि। वन्दे लक्ष्मीं परशिवमयीं शुद्ध